क्लैब्यम् मास्मगमपार्थ नैतत्त्वै उपपद्यते क्षुद्रम् हृदय दौर्बल्यम् यत्त्वोत्तिष्ठ परन्तप। హైందవీ వారి ఆధ్వర్యంలో శతశ్లోక యువగీతలోని 100 భగవద్గీత శ్లోకాలను నేర్చుకునే ప్రయత్నం చేస్తున్నాము. అందులో భాగముగా 19వ రోజు 73వ శ్లోకం నుండి 76వ శ్లోకం వరకు సాధన చేద్దాము. ఓం శ్రీకృష్ణ పర ब्रह्मणे नमः। ॐ श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता मयोनिर्महद्ब्रह्मा मम यो निर्महद्ब्रह्मा तस्मिन् गर्भं दधाम्यहम् तस्मिन् गर्भं दधाम्यहम् संभवः सर्वभूतानां संभवः सर्वभूतानां ततो भवति भारत ततो भवति भारत मम यो निर्महद् ब्रह्मा तस्मिन् गर्भं दधाम्यहम् मम यो निर्महद् ब्रह्मा तस्मिन् गर्भं दधाम्यहम् संभवः सर्वभूतानां ततो भवति भारत संभवः सर्वभूतानां ततो भवति भारत मम यो निर्महद् ब्रह्मा तस्मिन् गर्भं दधाम्यहम् संभवः सर्वभूतानां ततो भवति भारत मम यो निर्महद् ब्रह्मा तस्मिन् गर्भं दधाम्यहम् संभवः सर्वभूतानां ततो भवति भारत सत्वं रजस्तम इति सत्वं रजस्तम इति गुणाः प्रकृतिसंभवाः गुणाः प्रकृतिसंभवाः निबध्नन्ति महाबाहो निबध्नन्ति महाबाहो देहे देहिनमव्ययम् देहे देहिनमव्ययम् सत्वं रजस्तम इति गुणाः प्रकृतिसंभवाः सत्वं रजस्तम इति गुणाः प्रकृतिसंभवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् निबध्नन्ति महाबाहो देहे देहिनमव्ययम् सत्वं रजस्तम इति गुणाः प्रकृतिसंभवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् सत्वं रजस्तम इति गुणाः प्रकृतिसंभवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् ऊर्ध्वं गच्छन्ति सत्त्वस्था ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः अधो गच्छन्ति तामसाः
ऊर्ध्वं गच्छन्ति सत्वस्था मध्ये तिष्ठन्ति राजसाः ऊर्ध्वं गच्छन्ति सत्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः ऊर्ध्वं गच्छन्ति सत्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः ऊर्ध्वं गच्छन्ति सत्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्